श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तरगतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये चतुर्दशोऽध्यायः। कृष्णो विमोच्य पितरावभिवन्द्य सर्ववन्द्योऽपि रामसहितः प्रतिपालनाय धर्मस्य राज्यपदवीं प्रणिधाय चोग्रसेने द्विजत्वमुपगम्य मुमोचनन्दम्। नन्दोऽपि सान्त्ववचनैरनुनीय मुक्तः कृष्णेन तच्चरणपङ्कजमात्मसंस्थम् कृत्वा जगामसह गोपगणेन कृच्छ्राध्यायन् जनार्दनमुवास वने सभार्यः। कृष्णोऽप्यवन्तिपुरवासिनमेत्य विप्रं सान्दीपनिं सह बलेन ततोऽध्यगीष्ट। वेदान् सकृन्निगदितान् निखिलाश्च विद्याः सम्पूर्णसंविदपि दैवतशिक्षणाय। धर्मो हि सर्वविदुषामपि दैवतानां प्राप्ते नरेषु जनने नरवत्प्रवृत्तिः। ज्ञानादिगूहनमुताध्ययनादिरत्र तज्ज्ञापनार्थमवसद्भगवान् गुरौ च। गुरुवर्थमेष मृतपुत्रमदात् पुनश्च रामेण सार्धमगमन्मधुरां रमेशः। पौरैः स जानपदबन्धुजनैरजस्रमभ्यर्चितोऽन्यवसदिष्टकृदात्मपित्रोः। सर्वेऽपि ते पतिमवाप्य हरिं पुरा हि तप्ता हि भोजपतिना मुमुदुर्नितान्तम्। किं वाच्यमत्र सुतमाप्य हरिं स्वपित्रोर्यत्राखिलस्य सुजनस्य बभूव मोदः। कृष्णाश्रयो वसति यत्र जनोऽपि तत्र वृद्धिर्भवेत् किमु रमाधिपतेर्निवासे। वृन्दावनं यदधिवासत आस सध्यं माहेन्द्रसद्मसदृशं किमु तत्र पुर्याम्। येनाधिवासं वृषभो जगतां विधत्ते विष्णुस्ततो हि वरता सदने विधातुः। तस्मात् प्रभोर्निवसनान् मधुरापुरी सा शश्वत्समृद्धजनसङ्कुलिता बभूव। रक्षत्यजेत्रिजगतां परिरक्षकेऽस्मिन् सर्वान् यदून्मगधराजसुते स्वभर्तुः। कृष्णान्मृतिं पितुरवाप्य समीपमस्ति प्रास्ति शशंसतुरतीव च दुःखिते स्मै। श्रुत्वैव तन्मगधराज उरुप्ररूढबाह्वोर्बलेन न जितो युधि सर्वलोकैः। ब्रह्मेश चण्डमुनिदत्तवरैरजेयो मृत्यूज्झितश्च विजयी जगतश्चुकोप। क्षुब्धोऽतिकोपवशतः स्वगदाममोघान् दत्तां शिवेन जगृहे शिवभक्तवन्द्यः। शैवागमाखिलविदत्र च सुस्थिरोऽसौ चिक्षेपयोजनशतं सतुतां परस्मै। अर्वाक्पपात च गदा मधुराप्रदेशात् सा योजनेन यदिमं प्रजगादपृष्टः। एकोत्तरामपि शताच्छतयोजनेति देवर्षिरत्र मधुरां भगवत्प्रियार्थे। शक्तस्य चापि हि गदा प्रतिघातने तु शुश्रूषणं मदुचितन्त्विति चिन्तयानः। विष्णोर्मुनिः स निजगादह योजनोऽनं मार्गं पुरो भगवतो मगधेशपृष्टः। क्षिप्ता तु सा भगवतोऽथ गदाजराख्यां तत्सन्धिनीमसुभिराशु वियोज्य पापाम्। मर्त्याशनीं भगवतः पुनराज्ञयैव याता गिरीशसदनं मगधं विसृज्य। राजा स्वमातृत उतो गदया च हीनः क्रोधात् समस्तनृपतीनभिसन्निपात्य। अक्षौहिणीत्र्यधिकविंशयुतोऽतिवेलं दर्पोद्धतः सपदि कृष्णपुरीं जगाम। सर्वां पुरीं प्रतिनिरुध्य दिदेशविन्दविन्दानुजौ भगवतः कुमतिः सदूतौ। तावूचतुर्भगवतेस्य वचोतिदर्पपूर्णं तथा भगवतोऽप्यपहासयुक्तम्। लोके प्रतीपबलपौरुषसाररूपस्त्वं ह्येकयेष्य भवतो बलवीर्यसारम्। ज्ञात्वा सुतेन तु मया प्रतिपादिते हि कंसस्य वीर्यरहितेन हतस्त्वया सह। सोऽहं हि दुर्बलतमो बलिनां वरिष्ठं कृत्वैव दृष्टिविषयं विगतप्रतापः। यास्ये तपोवनमथो सहितः सुताभ्यां क्षिप्रं ममाद्य विषयो भवचक्षुषोतः।
साक्षेपमीरितमिदं बलदर्पपूर्णमात्मापहाससहितं भगवान् निशम्य सत्यं तदित्युरुवचोऽर्थवदित्यूदीर्यमन्दं प्रहस्य निरगात्सहितो बलेन द्वारेषु सात्यकिपुरःसरमात्मसैन्यं त्रिष्वभ्युदीर्य भगवान् स्वयमुत्तरेण रामद्वितीय उदगान् मगधाधिराजं योद्धृन्पेन्द्रकटकेन युतं परेशः तस्येच्छयैव पृथिवीमवतेरुराशु तस्यायुधानि सबलस्य सुभास्वराणि शार्ङ्गासि चक्रधरतूणगदा स्वकीया जग्राहदारुकगृहीतरथे स्थितः सः आरुह्य भूमयरथं प्रतियुमश्वैर्वेदात्मकैर्धनुरधिज्यमथ प्रगृह्य शार्ङ्गं शरांश्च निशितान् मगधाधिराजमुग्रन् नृपेन्द्रसहितं प्रययौ जवेन रामः प्रगृह्य मुसलं सहलं च यानमास्थाय सायकशरासनतूणयुक्तः सैन्यं जरासुतसुरक्षितमभ्यधावद्धर्षान्नदन्नुरुबलोरिबलैरधृष्यः उद्वीक्ष्य कृष्णमभियान्तमनन्तशक्तिं राजेन्द्रवृन्दसहितो मगधाधिराजः उद्वेलसागरवदाश्वभियाय कोपान्नानाविधायुधवरैरभिवर्षमाणः तं वैचुकोपयिषुरग्रत उग्रसेनं कृष्णो निधाय समगात् स्वयमस्य पश्चात् दृष्ट्वाग्रतो मगधराट् स्थितमुग्रसेनं कोपाच्चलत्तनुरिदं वचनं बभाषे पापापयाहि पुरतो मम राज्यकामनिर्लज्जपुत्रवधकारणशत्रुपक्ष त्वञ्जीर्णबस्तसदृशो न मयेह वध्यः सिंहो हि सिंहमभियाति न वै शृगालम् आक्षिप्त इत्थममुनाथ स भोजराजस्तूणात् प्रगृह्य निशितं शरमाशुतेन छित्त्वा जरासुतधनुर्बलवन्ननादविव्याधसायकगणैश्च पुनस्तमुग्रैः अन्यच्छरासनवरं प्रतिगृह्य कोपसंरक्तनेत्रमभियान्तमुदीक्ष्य कृष्णः भोजाधिराजवधकाङ्क्षिणमुग्रवेगं बार्हद्रथं प्रतिययौ परमो रथेन आयान्तमीक्ष्य भगवन्तमनन्तवीर्यं चेदीशपौण्ड्रमुखराजगणैः समेतः नानाविधास्त्रवरशस्त्रगणैर्ववर्षमेरुं यथा घन उदीर्णरवो जलौघैः शस्त्रास्त्रवृष्टिमभितो भगवान् विवृश्य शार्ङ्गोत्थसायकगणैर्विरथाश्वसूतं चक्रे निरायुधमसौ मगधेन्द्रमाशुच्छिन्नातपत्रवरकेतुमचिन्त्य शक्तिः नैनं जघान भगवान् सुशकं च भीमे भक्तिं निजां प्रथयितुं यश उच्चधर्मम् चेदीशपौण्ड्रकसकीचकमद्रराजसाल्वैकलव्यकमुखान् विरथांश्चकार ये चापि हंसडिभिकद्रुमरुक्मिमुख्या बाह्लीकभौमसुतमैन्दपुरःसराश्च सर्वे प्रदुद्रुवुरजस्य शरैर्विभिन्ना अन्ये च भूमिपतयो य इहासुरुर्व्याम् छिन्नायुधध्वजपताकरथाश्वसूतवर्माण उग्रशरताडितभिन्नगात्राः स्रस्ताम्बराभरणमूर्धजमाल्यहीना रक्तं नमन्त उरुदुद्रुवुराशुभीताः शोच्यान् दशामुपगतेषु नृपेषु सर्वेष्वात्तायुधेषु हरिणा युधिविद्रवत्सु नानायुधाढ्यमपरं रथमुग्रवीर्य आस्थाय मागधपतिः प्रससार रामम् आधावतोऽस्य मुसलेन रथं बभञ्जरामो गदामुरुतरोरसिसोऽपि तस्य चिक्षेपतं च मुसलेन तताडरामस्तावुत्तमौ बलवतां युयुधात उग्रम् तौ चक्रतुः पुरुनियुद्धमपि स्म तत्र सञ्चूर्ण्य सर्वगिरिवृक्षशिलासमूहान् दीर्घन्नियुद्धमभवत्सममेतयोस्तु वज्राद्दृढाङ्गतमयोर्बलिनोर्नितान्तम् श्रुत्वाथ शङ्खरवमम्बुजलोचनस्य विद्रावितानपि नृपानभिवीक्ष्य रामः युध्यन्तमीक्ष्य च रिपुं ववृधे बलेन त्यक्त्वा रिपुं मुसलमादद आश्वमोघम् तेनाहतः शिरसि सम्मुमुहेति वेलं बार्हद्रथो जगृहयेन मथो हलीसः
तत्रैकलव्य उत कृष्णशरैः पलायन्नस्त्राणि रामशिरसि प्रमुमोच शीघ्रम् भीतेन तेन समरं भगवाननिच्छन् प्रद्युम्नमाश्वसृजदात्मसुतं मनोजम् प्रद्युम्न एनमभियाय महास्त्रजालैरामस्तु मागधमथात्मरथं निनाय युद्ध्वा चिरं रणमुखे भगवत्सुतौसौ चक्रे निरायुधममुं स्थिरमेकलव्यम् अंशेन यो भुवमगान्मणिमानिति स्म सक्रोधतन्त्रकगणेष्वधिपो निषादः प्रद्युम्नमात्मनि निधाय पुनः स कृष्णः संहृत्यमागधबलन्निखिलं शरौघैः भूयश्च मोमभिविनेतुमुदारकर्मा बार्हद्रथं त्वमुच दक्षय पौरुषोजः व्रीडानताच्छविमुखः सहितो नृपैस्तैर्बार्हद्रथः प्रतिययौ स्वपुरीं सपापः आत्माभिषिक्तमपि भोजवराधिपत्ये दौहित्रमग्रत उत प्रणिधाय मन्दः जित्वा तमूर्जितबलं भगवानजेशशक्रादिभिः कुसुमवर्षिभिरीड्यमानः रामादिभिः सहित आशुपुरं प्रविश्य रेमेऽभिवन्दितपदो महतां समूहैः वर्धत्सु पाण्डुतनयेषु चतुर्दशन्तु जन्मर्क्षमासतनयस्य सहस्रदृष्टेः प्रत्याब्दिकं मुनिगणान् परिवेशयन्ती कुन्ती तदा स बहुकार्यपरा न यज्ञा तत्काल एव नृपतिः सह माद्रवत्या पुंस्कोकिलाकुलितफुल्लवनन्ददर्श तस्मिन् वसन्तपवनस्पर्शेऽधितः स कन्दर्पमार्गणवशं सहसा जगाम जग्राहतामथतया रममाण एव यातो यमस्य सदनं हरिपादसङ्गी पूर्वं शचीरमणमिच्छत एष विघ्नं शक्रस्य तद्दर्शनोपगतो हि चक्रे तेनैव मानुषमवाप्य रतिस्थ एव पञ्चत्वमापरति विघ्नमपुत्रताञ्च स्वात्मोत्तमेष्वथ सुरेषु विशेषतश्च स्वल्पोऽपि दोष उरुतामभियाति यस्मात् माद्रीपतिं मृतमवेक्ष्य रुरावदूरात् तच्छुश्रुवुश्च पृथया सह पाण्डुपुत्राः तेष्वागतेषु वचनादपि माद्रवत्याः पुत्रान्निवार्य च पृथा स्वयमेव चागात् पत्युः कलेवरमवेक्ष्य निशम्य माद्र्याः कुन्ती भृशं व्यथितहृत्कमलैव माद्रीम् धिक्कृत्य चानुमरणाय मतिञ्चकार तस्यास्वनोरुदितजः श्रुत आशुपार्थैः तेष्वागतेष्वधिक आसविराव एतं सर्वेऽपि शुश्रुवुरषिप्रवरा अथात्र आजग्मुरुत्तमकृपा ऋषिलोकमध्ये पत्नी नृपानुगमनाय च पस्पृधाते ते सन्निवार्य तु पृथामथमाद्रवत्या भर्तुः सहानुगमनं बहुशोऽर्थयन्त्याः संवादमेव निजदोषमवेक्ष्य तस्याश्चक्रुः सदावगतभागवतोच्च धर्माः भर्तुर्गुणैरनधिकौ तनयार्थमेव माद्र्या कृतौ सुरवरावधिकौ स्वतोऽपि तेनैव भर्तृमृतिहेतुरभूत् समस्तलोकैश्च नातिमहिता सुगुणापि माद्री पाण्डोः सुता मुनिगणैः पितृमेधमत्र चक्रुर्यथावदथ तेन सहैव माद्री हुत्वात्मदेहमुरुपापमदः कृतं च सम्मार्ज्य लोकमगमन्निजभर्तुरेव पाण्डुश्च पुत्रकगुणैः स्वगुणैश्च साक्षात् कृष्णात्मजः सततमस्य पदैकभक्तः लोकानवापविमलान् महितान् महद्भिः किञ्चित्रमत्र हरिपादविनम्रचित्ते पाण्डोः सुताश्च पृथया सहिता मुनीन्द्रै नारायणाश्रमत आशुपुरं स्वकीयम् जग्मुस्तथैव धृतराष्ट्रपुरो मुनीन्द्राः वृत्तं समस्तमवदन्ननुजं मृतं च तूष्णीं स्थिते च नृपतौ तनुजे च नद्याः क्षत्तर्युताप्त उरुमोदमतीव पापाः ऊचुः सुयोधनमुखाः सहसौबलेन पाण्डोर्मृतिः किल पुरातनयाः क्व तस्य नक्षेत्रजा अपि मृते पितरि स्वकीयैः संयन्नियोगमनवाप्य भवाय योग्याः तेषामितीरितवचो नु जगादवायुराभाष्य कौरवगणान् गगनस्थ एव
एते हि धर्ममरुदिन्द्रभिषग्वरेभ्यो जाताः प्रजीवति पितर्युरुधर्मसाराः शक्याश्च नैव भवतां क्वचिदग्रहाय नारायणेन सततं परिरक्षिता यत् वायोरदृश्यवचनं परिशङ्कमानेष्वाविर्बभूव भगवान् स्वयमब्जनाभः व्यासस्वरूप उरु सर्वगुणैकदेह आदायतान विशदाशु च पाण्डुगेहम् तत्स्वीकृतेषु सकला अपि भीष्ममुख्या वैचित्रवीर्यसहिताः परिपूज्य सर्वान् कुन्त्या सहैव जगृहुः सुभृशं तदार्ता वैचित्रवीर्यतनयाः सहसौबलेन वैचित्रवीर्यतनयाः कृपतो महास्त्राण्यापुश्च पाण्डुतनयैः सह सर्वराज्ञाम् पुत्राश्च तत्र विविधा अपि बालचेष्टाः कुर्वत्सु वायुतनयेन जिताः समस्ताः पक्वोरुभोज्यफलसन्नयनाय वृक्षेष्वारूढराजतनयानभिवीक्ष्य भीमः पादप्रहारमुरुवृक्षतले प्रदाय साकं फलैर्विनिपतत्सु फलान्यभुङ्क्त युद्धे नियुद्ध उत धावन उत्प्लवे च वारिप्लवे च निखिलान् सहितान् कुमारान् एको जिगाय तरसा परमार्यकर्मा विष्णोः सुपूर्णसदनुग्रहतः सुनित्यात् सर्वान् प्रगृह्य विनिमज्जति वारिमध्ये श्रान्तान् विसृज्य हसति स्म स विष्णुपद्याम् सर्वानुदूह्य च कदाचिदुरुप्रवाहां गङ्गां सतारयति सारसुपूर्णपौंस्यः द्वेषं हृतेन हि हरौ तमसि प्रवेशः प्राणे च तेन जगति मनुतौ प्रपन्नौ तत्कारणान्यकुरुतां परमौकरांसि देवद्विषां सततविस्तृतसाधुपौंस्यौ दृष्ट्वा मितान्यथकरांसि मरुत्सुतेन नित्यं कृतानि तनया निखिलाश्च राज्ञाम् तस्यामितं बलमुदीक्ष्य सदोरुवृद्धद्वेषा बभूवुरथमन्त्रममन्त्रयंश्च ये ये हि तत्र नरदेवसुताः सुरांशाः प्रीतिं परां पवनजे निखिला अकुर्वन् तांस्तान् विहाय दितिजा नरदेववंशजाता विचार्य वधनिश्चयमस्य चक्रुः अस्मिन् हते विनिहता अखिलाश्च पार्थाः शक्यो बलाच्च न निहन्तुमयं बलाढ्यः छद्मप्रयोगत इमं विनिहत्य वीर्यात् पार्थं निहत्य निगडे च विदध्महेन्यान् एवं कृते निहतकण्टकमस्य राज्यं दुर्योधनस्य तु भवेन्न ततोऽन्यथा स्यात् अस्मिन् हते निपतिते च सुरेन्द्रसूनौ शेषा भवेयुरपि सौबलिपुत्रदासाः एवं विचार्य विषमुल्बणमन्तकाभं क्षीरोदधेर्मथनजं तपसा गिरीशात् शुक्रेण लब्धममुतः सुबलात्मजेन प्राप्तं प्रतोष्य मरुतस्तनयाय चादुः सम्मन्त्र्य राजतनयैर्धृतराष्ट्रजैस्तद्दत्तं स्वसूदमुखतोऽखिलभक्ष्यभोज्ये ज्ञात्वा युयुत्सुगदितं बलवान् स भीमो विष्णोरनुग्रहबलाज्जरयाञ्चकार जीर्णे विषे कुमतयः परमाभितप्ताः प्रासादमाशु विदधुर्हरिपादतो ये ज्ञात्वा युयुत्सुमुखतः स्वयमत्र चान्ते सुष्वापमारुतिरमा धृतराष्ट्रपुत्रैः दोषान् प्रकाशयितुमेव विचित्रवीर्यपुत्रात्मजेषु नृवरं प्रतिसुप्तमीक्ष्य बद्ध्वाभिमन्त्रणदृढैरयसा कृतैस्तं पाशैर्विचिक्षिपुरुदे हरिपादजायाः तत्कोटियोजनगभीरमुदं विगाह्य भीमो विजृम्भणत एव विवृश्य पाशान् उत्तीर्य सज्जनगणस्य विधाय हर्षन्तस्थावनन्तगुणविष्णुसदातिहार्दः तं वीक्ष्य दुष्टमनसोऽतिविपन्नचित्ताः सम्मन्त्य भूय उरुनागगणानथाष्टौ शुक्रोक्तमन्त्रबलतः पुर आह्वयित्वा पश्चात् सुपञ्जरगतान् प्रददुस्वसूते दुर्योधनेन पृथुमन्त्रबलोपहूतांस्तत्सारथिः फणिगणान् पवनात्मजस्य सुप्तस्य विस्तृत उरस्य मुचद्विशीर्णदन्ता बभूवुरमुमाशु विदश्य नागाः क्षिप्त्वा सुदूरमुरुनागगणानथाष्टौ तद्वंशजान् स विनिहत्य पिपीलिकावत्
जघ्ने च सूतमपहस्तत एव भीमः सुष्वापपूर्ववदनुत्थित एव तल्पात् तत्तस्य नैजबलमप्रतिमन्निरीक्ष्य सर्वे क्षितीशतनया अधिकं विषेदुः निःश्वासतो दर्शनादपि भस्म येषां भूयासुरेव भुवनानि च ते मृषासन् दद्भिर्विदश्यन विकारममुष्य कर्तुं शेकुर्भुजङ्गमवरा अपि सुप्रयत्नाः कस्यापि नेदृशबलं श्रुतपूर्वमासीद्दृष्टं किमुस्म तनयेऽपि हिरण्यकस्य स्वात्मावनार्थमधिकां स्तुतिमेव कृत्वा विष्णोः स दैत्यतनयो हरिणावितोऽभूत् नत्वौरसं बलममुष्य सकृष्यते हि भृत्यैर्बलात् स पितुरौरसमस्य वीर्यम् नैसर्गिकं प्रियमिमं प्रवदन्ति विप्रा विष्णोर्नितान्तमपि सत्यमिदं ध्रुवं हि नैवान्यथौरसबलं भवतीदृशं तदुत्साद्य एष हरिणैव सहैषणोऽर्थः कृष्णः किलैष च हरिर्यदुषु प्रजातः सोऽस्याश्रयः कुरुत तस्य बहुप्रतीपम् सम्मन्त्र्य चैव मतिपापतमा नरेन्द्रपुत्रा हरेश्च बहुचक्रुरथप्रतीपम् तैः प्रेरिता नृपतयः पितरश्च तेषां साकं बृहद्रथसुतेन हरेः सकाशम् युद्धाय जग्मुरमुनाष्टदशेषु युद्धेष्वत्यन्तभग्नबलदर्पमदानिवृत्ताः तेनागृहीतगजवाजिरथा नितान्तं शस्त्रैः परीक्षततनूभिरलं वमन्तः रक्तं विशस्त्रकवचध्वजवाजिसूतास्रस्ताम्बराश्रथितमूर्धजिनो निवृत्ताः एवं बृहद्रथसुतोऽपि सुशोच्यरूप आर्तो ययौ बहुश एव पुरं स्वकीयम् कृष्णेन पूर्णबलवीर्यगुणेन मुक्तो जीवेत्यतीव विजितः श्वसितावशेषः एवं गतेषु बहुशो नतकन्धरेषु राजस्वजोऽपि मधुरां स्वपुरीं प्रविश्य रामेण सार्धमखिलैर्यदुभिः समेतो रेमे रमापतिरचिन्त्य बलो जयश्रीः व्यर्थोद्यमाः पुनरपि स्म सधार्तराष्ट्रा भीमन्निहन्तुमुरुयत्नमकुर्वताज्ञाः राज्ञान् सुतास्तमखिलं समृषैव कृत्वा चक्रे जयाय च दिशां बलवान् प्रयत्नम् प्राचीनदिशं प्रथममेव जिगाय पश्चाद्याम्याञ्जलेश परिपालितया सहान्याम् यौतौ पुरातनदशाननकुम्भकर्णौ मातृश्वसातनयताञ्च गतौ जिगाय पूर्वस्तयोर्हिदमघोषसुतः प्रजातः प्राहुश्च यन्नृपतयः शिशुपालनाम्ना अन्यं वदन्ति च करुषं नृपं तथान्यं मातृश्वसातनयमेव च दन्तवक्त्रम् जित्वैव तावपि जिगाय च पौण्ड्रकाख्यं शौरेः सुतं सुतमजैदथ भीष्मकस्य यः पूर्वमासदितिजो नरहेल्वलाख्यो रुग्मीति नाम च बभूव सकुण्डिनेशः भागेत एव तनयस्य स एव वह्नेर्नाम्ना शुचेः स तु पितास्य हि मित्रभागः राह्वंशयुक्ततनुजौ क्रथकैशिकाख्यौ भागौ तथाग्निसुतयोः पवमानशुन्ध्योः बन्धोर्निजस्य तु बलं सुपरीक्षमाणः शल्योऽपि तेन युयुधे विजितस्तथैव भीमो जिगाय युधिवीरमथैकलव्यं सर्वे नृपाश्च विजिता अमुनैवमेव तद्बाहुवीर्यपरिपालित इन्द्रसूनुः शेषान् नृपाश्च समजैद्बलवानयत्नात् साल्वञ्च हंसडिभिकौ च विजित्य भीमो नागाह्वयं पुरमगात् सहितोऽर्जुनेन तद्बाहुवीर्यमथ वीक्ष्य मुमोदधर्मसूनुः समात्र्यमजो विदुरः स भीष्मः अन्ये च सज्जनगणाः सह पौरराष्ट्राः श्रुत्वैव सर्वयदवो जहृषुर्नितान्तम् कृष्णः सुयोधनमुखाक्रममाम्बिकेयं जानन् स्वपुत्रवशवर्तिनमेव गत्वा श्वाफल्किनो गृहममुन् धृतराष्ट्रशान्त्यै गन्तुं दिदेश गजनामपुरं परेशः सोयाद्गजाह्वयममुत्र विचित्रवीर्यपुत्रेण भीष्मसहितैः कुरुभिः समस्तैः सम्पूजितः कतिपयानवसच्च मासान् ज्ञातुं हि पाण्डुषु मनः प्रसृतिं कुरूणाम्
ज्ञात्वा स कुन्तिविदुरोक्तित आत्मना च मित्रारिमध्यमजनां स्तनयेषु पाण्डोः विज्ञाय पुत्रवशगं धृतराष्ट्रमञ्जः साम्नैव भेदसहितेन जगाद विद्वान् पुत्रेषु पाण्डुतनयेषु च साम्यवृत्तिः कीर्तिं च धर्ममुरुमेषि तथार्थकामौ प्रीतिं परां त्वयि करिष्यति वासुदेवः साकं समस्तयदुभिः सहितः सुराद्यैः धर्मार्थकामसहितां च विमुक्तिमेषि तत्प्रीतितः सुनियतं विपरीतवृत्तिः यास्येव राजवर तत्फलवैपरीत्यमित्थं वचो निगदितं तव कार्ष्णमद्य इत्थं समस्तकुरु मध्य उपात्तवाक्यो राजापि पुत्रवशगो वचनं जगाद सर्वं वशे भगवतो न वयं स्वतन्त्रा भूभारसंवृतिकृते स इहावतीर्णः एवं निशम्य वचनं स तु यादवोऽस्य ज्ञात्वा मनोऽस्य कलुषं तव नैव पुत्राः इत्यूचिवान् सह मरुत्तनयार्जुनाभ्यां प्रायात् पुरीं च सह देवयुतः स्वकीयाम् ज्ञानं तु भागवतमुत्तममात्मयोग्यं भीमार्जुनौ भगवतः समवाप्य कृष्णात् तत्रोषतुर्भगवता सह युक्तचेष्टौ सम्पूजितौ यदुभिरुत्तमकर्मसारौ प्रत्युद्यमो भगवतापि भवेद्गदायाः शिक्षा यदा भगवता क्रियते न चेमं कुर्यामिति स्म भगवत्समनुज्ञयैव रामादशिक्षदुरुगाय पुरः स भीमः रामोऽपि शिक्षितमरीन्द्रधरात् पुरोऽस्य भीमे ददावथ वराणि हरेरवाप अस्त्राणि शक्रतनयः सह देव आरनीतिं तथोद्धवमुखात् सकलामुदाराम् कृष्णोऽथ चौपगविमुत्तमनीतियुक्तं सम्प्रेषयन्निदमुवाचः गोकुलाय दुःखं विनाशय वचोभिररे मदीयैर्नन्दादीनां विरहजं मम चाशु याहि मत्तो वियोग इह कस्यचिदस्ति नैव यस्मादहं तनुभृतान्निहितोऽन्तरेव नाहं मनुष्य इति कुत्र च वोस्तु बुद्धिर्ब्रह्मैव निर्मलतमं प्रवदन्ति मां हि पूर्वं यदाह्यजगरो निजगारनन्दं सर्वे न शेकुरथ तत्प्रविमोक्षणाय मत्पादसंस्पर्शतः सतदातिदिव्यो विद्याधरस्तदुदितन्निखिलं स्मरन्तु पूर्वं सरूपमदतः प्रजहास विप्रान्नित्यं तपः कृशतराङ्गिरसो विरूपान् तैः प्रापितः सपदि सोऽजगरत्वमेव मत्तो निजान्तनुमवाप्य जगादनन्दम् नायन्नरो हरिरयं परमः परेभ्यो विश्वेश्वरः सकलकारण आत्मतन्त्रः विज्ञाय चैनमुरुसंसृतितो विमुक्ता यान्त्यस्य पादयुगलं मुनयो विरागाः नन्दं यदा च जगृहे वरुणस्य दूतस्तत्रापि मां जलपतेर्गृहमाशु यान्तम् सम्पूज्य वारिपतिराह विमुच्य नन्दन्नायं सुतस्तव पुमान् परमः स एषः सन्दर्शितो ननु मयैव विकुण्ठलोको गोजीविनां स्थितिरपि प्रवरा मदीया मानुष्यबुद्धिमपनेतुमजे मयि स्म तस्मान्मयि स्थितिमवाप्य शमं प्रयान्तु श्रुत्वोद्धवो निगदितं परमस्य पुंसो वृन्दावनं प्रतिययौ वचनैश्च तस्य दुःखं व्यपोह्य निखिलं पशुजीवनानामायात् पुनश्चरणसन्निधिमेव विष्णोः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये 14. श्रीमद्वेषार्पणमस्तु।